तस्य भूषणं शास्त्र भूषणैकी प्रयोजन काकः कृष्णः पीकः कृष्णको वेदः पीककाकयो वसन् समये प्राप्ते काकः काकः पीकः यथा चिन्तत् तथा वाचो यथा वाचस्तथा क्रिया चिन्ते वाण्या क्रिया च साधु नामेकरूपता सर्वमयी माता सर्वदेवमयः पिता मातरं पितरं तस्मात् सर्वत्रेण भुजये सुखार्ति तेजे त्यजे विद्यार्थी तेजे सुखम सुखार्थिन कुतो विद्यार्थिन सुखम आपुजा संपादो